नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। व्याजस्वीकृत सेवया विधुरभूदग्रेसर श्रीमताम् मानव्याहति कैतवा वनमनादीशस्त्रिलोकीपतिः संभिन्नाब्जकुलप्रसूति विभवा दम्भोजमब्जालयो यस्य श्रीगिरिजापदाम्बुजयुगं तत्स्यादभीष्टप्रदम्। मान्याः सर्वे संस्कृत शौर्यमिति पटले संबद्धाः विद्वांसः सभ्याश्च साम्प्रतं शास्त्रचर्चायाः विद्यते अयम् अभिनवः क्रमः। अयं क्रमः अनवरतं शास्त्रचर्चा संबद्धः एतत् प्रमापयति यत् भारतीयाः यस्यां कस्यामपि परिस्थितौ शास्त्रचर्चया कथमपि विरताः न भवन्ति। अयं यः उपक्रमः कल्पितः तदर्थं संस्कृत शौर्यम् इति नामकेन संस्थानेन संबद्धाः सर्वे साधुवादैः सभाज्यन्ते। अद्य अस्माकं प्रतिपाद्यः निरूपणीयः विषयः विद्यते साहचर्यनियमः। अयं साहचर्यनियमशब्दः अस्माकं संस्कृतज्ञानां कृते अत्यन्तं सुपरिचितः विद्यते। कारणं तत्र एतदेव अस्ति यत् प्रायः संस्कृतशास्त्राध्ययनरताः विद्वांसः बाल्यकालादेव व्याकरणशास्त्रस्य, न्यायशास्त्रस्य, काव्यशास्त्रस्य अध्ययनं नियमितं कुर्वन्त्येव। तत्र तर्कशास्त्राध्ययनावसरे प्रायः यत्र यत्र धूमः तत्र तत्र वह्निः इति साहचर्यनियमो व्याप्तिः इति सर्वे जानन्ति। अयं विषयः अत्यन्तं सुपरिचितः अस्ति संस्कृतविदाम्। अतएव मया अयं नितान्तं प्रसिद्धः विषयः अद्य प्रतिपादयितुम् अभ्युपगतः। साहचर्यनियमः इति यत् विद्यते वाक्यं, तत्र वाक्ये पदद्वयं विद्यते। एकं पदम् अस्ति साहचर्य इति, द्वितीयं पदम् अस्ति नियमः इति। वस्तुतः पदद्वय समन्वितम् एतद् वाक्यं व्याप्तेः लक्षणं विद्यते। साहचर्य नियमः व्याप्तिः अतएव एतदुच्यते।
प्रायः भवति अयं भ्रमः यत् नहीं यत्र यत्र धूमः तत्र तत्र वह्निः इति साहचर्यनियमः व्याप्तिः। एतत् लक्षणमस्ति। एतत् लक्षणं नास्ति। यत्र यत्र धूमः तत्र तत्र वह्निः इति अभिनयः अस्ति। तत्र तर्कसङ्ग्रहे एतत् प्रतिपादितं विद्यते। विद्वांसः ये तर्करसिकाः ते सम्यक् अवगच्छन्ति एतत् तथ्यं। तर्हि व्याप्तेः लक्षणम् अस्ति साहचर्यनियमः। अथ च यत्र यत्र धूमः तत्र तत्र वह्निः इति विद्यते अभिनयः। अर्थात् तार्किकाः अपि अभिनेतारः भवन्ति। अभिनयस्य आवश्यकता प्रायः जगति सर्वेषु क्षेत्रेषु भवत्येवेति सिद्धं भवति एतत् वचनेन। यत् यत्र यत्र धूमः तत्र तत्र वह्निः इति अभिनयः अस्ति। अथ च एतत् अभिनयानुरोधेन किं सिषाधैषितम् अस्ति? सिषाधैषितं विद्यते साहचर्य नियमः। सिषाधैषितः विद्यते व्याप्तिलक्षणत्वेन। अत्रापि अस्माभिः एतद् विज्ञातव्यं यत् यत्र यत्र धूमः तत्र अग्निः एवमपि वाक्यं तावत् ग्रन्थेषु उपलब्धं विद्यते। पुनः केषुचित् ग्रन्थेषु यत्र यत्र धूमः तत्र तत्र वह्निः इति अभिनय वाक्यं तावत् उपलब्धं भवति। एवमपि दृश्यते यत्र धूमः तत्र अग्निः इति साहचर्यनियमो व्याप्तिः। तर्हि एवम् अभिनयवाक्ये मनाग्भेदः अपि दृश्यते। अस्य समीक्षणमपि अस्माभिः कर्तव्यम्। अत्यन्तं सरलं वाक्यमस्ति। मान्याः भवन्तः जानन्ति यत् अत्यन्तं सरलं भाति तस्य प्रतिपादनं कदाचित् अत्यन्तं महत्त्वपूर्णम् अथ च जटिलं भवति। व्याप्तिः विषयः अत्यन्तं महत्त्वपूर्णः विद्यते तर्कशास्त्रे। परं तर्कशास्त्रं व्याकरणशास्त्रमिव नास्ति। व्याकरणशास्त्रं दर्शनेन प्रतिभाति यत् अत्यन्तं सरलमस्ति। परं यदा तस्य आपाततः सारल्यम् अवलोक्य छात्राः तत्र प्रविशन्ति तर्हि अन्तः व्याकरणशास्त्रे महत् काठिन्यं विद्यते। बहु स्मर्तव्यं भवति। वृत्तिः, परिभाषा, सूत्रं, सूत्राणां क्रमः, क्रमानुरोधेन कस्य कुत्र अनुवर्तनं भवति, एतत् सर्वं बहु ध्येयं भवति। परं तर्कशास्त्रम् आपाततः सामान्यतः प्रथमदर्शने सति भीतिम् उत्पादयति। तत्र तर्कशास्त्रे यानि पदानि सन्ति अवच्छेदक अवच्छिन्न बहुलानि तेषां दर्शनेन। परम् अहं स्वानुभवाधारेण एतत् अत्र प्रतिपादयितुम् इच्छामि यत् यदि तस्य रहस्यम् अवच्छेदकावच्छिन्नादि पदस्य विज्ञातं तर्हि अन्तः प्रवेशे सति अत्यन्तं सारल्यमस्ति। न्यायशास्त्रावगमे काचित् बाधा नास्ति। अथ च
साहचर्यनियमः व्याप्तिः अस्याः व्याप्तेः समीक्षणमुखेन अस्माभिः एतत् अद्य शिक्षाधीशितं विद्यते। सामान्यतया इदानीं भवन्तः पश्यन्तु, साहचर्यनियमः व्याप्तिः, अथ च यत्र धूमः तत्र वह्निः, यत्र वह्निः तत्र धूमः इति न भवति। साहचर्य शब्दस्य अर्थः कः भवति? व्याकरणदृष्ट्या सः चरति इति सहचरः, सः चरतीति सहचरः, अर्थात् सः चरणं, सः वर्तनं, सः अवस्थानं तावत् एकाधिकस्यैव भवति। एकस्यैव एकस्मिन् सः अवस्थानं न वक्तुं शक्यते। तर्हि सः चरति, चरति अर्थात् वर्तते इति अर्थः कृतः अस्ति व्याख्याग्रन्थेषु। तर्हि सः चरति अर्थात् वर्तते इति सहचरः। इदानीं भवान् पृष्ठभागे पश्यति, गणेशपुरः दीपः प्रज्वलति, अत्र वह्निः अस्ति, परम् अस्य दीपस्थितस्य ज्वालाभूतस्य वह्नेः सहचरः कदाचित् घृतम् अस्ति, तत्र घृतं विद्यते, कदाचित् वर्तिः अस्ति, परं धूमः नास्ति। धूमः अवलोक्यते किं? नावलोक्यते। तर्हि दीपस्थः योऽयं वह्निः अस्ति, अस्य सहचरः धूमः नास्ति। पुनः भवान् महानसे गच्छतु, अथ च साम्प्रतिकमहानसे न। साम्प्रतं तु गैस् चुल्लिका भवति, तत्रापि दीपसदृशी स्थितिः भवति। दीपवत् तत्र ज्वाला प्रज्वलति, परं धूमस्य दर्शनं मनागपि कुत्रचित् न भवति। अतः साम्प्रतं तु महानसादौ अपि धूमः वह्निसहचरः नास्ति। एतत् अस्माभिः आञ्जस्येन अवधारयितुं शक्यते। परं ग्रामे, तर्हि ग्रामेपि तावत् नगरसदृशी स्थितिः साम्प्रतं सञ्जाता अस्ति। मन्यतां तत्र यथा पात्रविशेषे गैस् आगच्छति अस्माकं नगरेषु, तत्रापि गच्छति उज्ज्वला माध्यमेन। सर्वत्र साम्प्रतं गैस् चुल्लिकायाः प्रचारः प्रसारः जातः। परं तत्र किं बहुना ग्रामे तु तत्र गोमय निर्मितस्य गैस् इत्यस्यापि प्रयोगः क्रियते, अथ च तत्रापि धूमः न भवति। तर्हि महानसम् उदाहरणम् अस्ति। एतत् सर्वं जातं, तथापि आत्मनिर्भरस्य भारतस्य कल्पना क्रियते। कथमिति चेत् कदाचित् ये केपि अस्य गैस् संयन्त्रस्य व्यवस्थापकाः सन्ति, तत्र यदि काचित् बाधा भवति चेत् मूलरूपेण अस्माकं रसवती गृहे किम् आगमिष्यति, महानसे किं भविष्यति? कदाचित् काष्ठानां सञ्चयः भविष्यति, कदाचित् तत्र किमुच्यते, पूर्वं कोयला इत्यस्य प्रयोगः अस्माभिः कृतः। तत्र कोयला मध्येपि द्वैविध्यम् आसीत्, लकड़ी का कोयला अर्थात काष्ठ, कोयला इत्यस्य किं संस्कृतं भवति पश्यतु। संस्कृतभाषया व्यवहारः न भवति चेत्
तत्र भवति काठिन्यम्। अथ च प्रस्तर कृष्णवर्णः तत्र खण्डः अपि भवति, यस्य ज्वालनेन भवति भोजननिर्माणं। तात्पर्यं किमस्ति? तत्र धूमः भवति, वह्निः सहचरः, तत्र वह्निः भवति, अथ च वह्निः सहचरः तत्र धूमः अपि भवति। तर्हि सः चरति इति सहचरः। चरति इत्यस्य अर्थः अस्ति वर्तते, सः वर्तते इति सहचरः। चरति अर्थात् वर्तते। तर्हि धूमः अपि वह्निः सहचरः, वह्निः अपि धूमसहचरः। कुत्र तर्हि मूलरूपेण आत्मनिर्भर भारते यत्र परनिर्भरता नासीत्, अथ च भारतं ग्रामे मूलतः निवसति। साम्प्रतमपि ग्रामे अस्माभिः अयं वह्निः सहचरः धूमः सरलतया द्रष्टुं शक्यः। कुत्र कुत्र तत्र ग्रामे यज्ञशाला अपि प्राप्यते। प्रायः प्रतिग्रामं हवनादिकं प्रतिगृहं साम्प्रतमपि भवति। नगरे कदाचित् एतादृशी स्थितिः नास्ति। अथ च आत्मनिर्भरता तत्र भवति। तत्र यदि आम्रकाष्ठानाम् आवश्यकता अस्ति तर्हि प्रायः द्वारि एव अथवा परितः ग्रामस्य आम्रवृक्षाः भवन्ति। तत्र शुष्कानां शाखानामपि स्थितिः भवति। ततः आम्रकाष्ठस्य सुलभता भवति। अतः तत्र हवनादिकम् आत्मनिर्भरतया ग्रामे कर्तुं शक्यते। भोजननिर्माणमपि तत्र काष्ठं तत्र अग्निं ज्वालयितुं सुलभमस्ति, चुल्लिका अपि सुलभा भवति। अथ च यत्किमपि भोजननिर्माणार्थं गोधूमचूर्णादिकम् अपेक्षितमस्ति तत्तु कृषिक्षेत्रे उत्पन्नमेव भवति। तर्हि सर्वं तत्र सहजया सुलभं भवति। तत्र काचित् पराधीनता न दृश्यते साम्प्रतमपि। अथ च तत्र पशवः भवन्ति। पशूनां तावत् त्रासकर्तारः मशकाः भवन्ति। तान् मशकान् अपासर्तुमपि तत्र वह्नेः प्रज्वालनं प्रायः कृषकाः कुर्वन्ति। एतत् सर्वम् अस्माभिः प्रतिपाद्यते चेत् स्वीयः बाल्यकालः स्मर्यते। तत्र एतत् सर्वं दृष्टमस्ति। दृष्टं सर्वं प्रतिपाद्यते, भवन्तः अपि मन्ये स्मरन्ति। तर्हि तत्र गोशालायामपि वह्निः अस्ति, धूमः अस्ति। तत्र हवनं भवति। हवनकालेपि साम्प्रतं तादृशी काचित् व्यवस्था न जाता यत्र हवनं तादृशं भवेत् यत्र धूमः न स्यात्। अतः तत्रापि अस्माभिः आञ्जस्ये द्रष्टुं शक्यते यत् धूमः अस्ति, वह्निः अस्ति। वह्निः सहचरः, वह्निना सह वर्तते धूमः। अतः वह्निः सहचरः, सहचरतीति सहचरः, असहचरस्य भावः साहचर्यम्। तर्हि एतावता साहचर्यनियमः, सहचरे विद्यमानं यत् साहचर्यं तस्य साहचर्यस्य यः नियमः अस्ति सः नियमः व्याप्तिः इति उच्यते। तर्हि एतत् साहचर्यम् अस्माभिः ग्रामवासिभिः नगरवासिभिः अपि मूलतः ग्रामसम्बद्धैः एतत् अनुभूतं यत् गोशालायां
महानसे कदाचित् चत्वरेऽपि प्रायः यदा तत्र भवति शैत्यकालः तर्हि चतुष्पथे अपि जनानां शैत्यापनोदनकामनया बहवः भवन्ति सभ्याः ये तत्र चत्वरे काष्ठं वह्निं स्थापयन्ति। अथ च इयं स्थितिः नगरेपि अस्माभिः साम्प्रतं द्रष्टुं शक्यते यत् ये निर्धनाः तत्र तथा सम्पन्नाः न सन्ति शैत्यापकरणे आधुनिकसौविध्यसङ्ग्रहे तेषां कृते सर्वकारपक्षतः अपि यदा अत्यन्तम् अधिकं शैत्यं भवति तर्हि चतुष्पथेषु काष्ठानां वह्निसंयुक्तानां शुष्कानां तत्र स्थापनं भवति। तर्हि चत्वरे तर्हि महानसे चत्वरे गोष्ठे अस्माभिः एतद् दृष्टं यत् तत्र धूमः भवति अथ च वह्निः अपि भवति। सहचरः सह वर्तमानः इत्यस्य तात्पर्यं किमस्ति? सह नाम वह्निना सह धूमः, धूमेन सह वह्निः। महानसे चत्वरे गोष्ठे आदौ आदिपदेन हवने यज्ञे अन्यान्यपि बहूनि भवन्ति उदाहरणानि येषाम् अनुभवः भवादृशैः कर्तुं शक्यः। साम्प्रतं स्वतः भवन्तः चिन्तयन्तु, वह्निसहचरः धूमः अपि अस्ति, धूमसहचरः वह्निः अपि अस्ति। सहचरः नाम सह वर्तमानः, सह वर्तमानः अर्थात वह्निः अस्ति, धूमः अस्ति, महानसे चत्वरे गोष्ठे सह वर्तमानः। सह अर्थात सहैव वर्तमानः कुत्र? एकस्मिन् कुत्रचित् अधिकरणे। तो सह वर्तमानः ययोः सह वर्तमानता भवति तयोः सामानाधिकरण्यं भवति। अर्थात एकस्मिन् अधिकरणे अवस्थितता भवति। तर्हि धूमः वह्निः सह वर्तमानः अर्थात महानसे सह वर्तमानः अर्थात महानस रूपे अधिकरणे वह्निः अपि अस्ति, धूमः अपि अस्ति। अतः सह वर्तमानः। सहचरः सहचरः कस्मिंश्चित् अधिकरणे सहचरः भविष्यति न। सहचरणं सहवर्तनं सह अवस्थानं कुत्रचित् आधारे एव भविष्यति। सर्वैः मानवैः वह्निधूमयोः सहचरणं सहावस्थानं सहवर्तनम् अर्थात एकस्मिन् अधिकरणे भिन्नेषु भिन्नेषु स्थलेषु वह्निधूमयोः सामानाधिकरण्यम् अस्माभिः सर्वैः अनुभूतमस्ति। प्रायः अयमपि आक्षेपः तत्र आधुनिकाः तार्किकाणाम् उपरि कुर्वन्ति यद् वह्निं धूमम् अतिरिच्य कश्चन अन्यः नास्ति प्रकारः वह्निधूमयोः एव कथं बारं बारम् उच्चारणं क्रियते। इयं स्थितिः नास्ति। वह्निधूमयोः कथम् उदाहरणत्वेन सङ्ग्रहः नैयायिकैः कृतः तदनु वैयाकरणैः अपि यदा अनुमानचर्चा क्रियते चेत् तेपि वह्निधूमयोः एव ग्रहणं कुर्वन्ति। तत्र कारणं किमस्ति? वह्नितत्त्वं धूमतत्त्वम् अस्माकं जीवनसम्बद्धं तावत् सृष्टेः आरम्भकालतः एव अस्ति। अथ च यावत् सृष्टिः अस्ति तावत् वह्निधूमयोः स्थितिः भविष्यत्येव। एतत् सर्वम् अस्माकं महर्षयः सम्यक् आकलय्य वह्निधूमयोः उदाहरणत्वेन उपस्थापनं कृतवन्तः।
एतावता एतत् सिद्धं भवति। अन्यथा एतदपि वक्तुं शक्यते यत् अहम् अत्र उपस्थितः अस्मि, अथ च संस्कृतशौर्यम् इति पटलमाध्यमेन सर्वत्र मम साम्प्रतं साहचर्य नियमं पुरस्कृत्य व्याख्यानं प्रचलति। तर्हि यत्र यत्र मम भाषणं तत्र तत्र मम स्थितिः एवमपि वक्तुं शक्यते। धूम वह्नि सदृशी एव स्थितिः अस्ति। यदि मम भाषणम् अस्ति तर्हि इदं मम भाषणं सजीवं भाषणं, सचलं भाषणं, सचित्रं भाषणं मम उपस्थितिमन्तरा न सम्भवति। अब सचलं सजीवम् एतत् सर्वं कथम् उक्तम्? एतत् सम्भाषणं भवति, अहं फिनिश् करोमि, पूरयामि, अनन्तरं यथेच्छं भवता तत्र संस्कृतशौर्यम् उपरि गत्वा अस्माकं भाषणं श्रोतुं शक्यते। तर्हि एतत् सर्वं विशेषणम् अस्मात् कारणात् दत्तं, येन मम भाषणस्य अथ च सजीव सचित्र उपस्थितेः नियतसाहचर्यं सम्भवदुक्तिकं स्यात्। तात्पर्यं यत्र यत्र मम एवं उपस्थितिः अस्ति भाषमाणा, तत्र तत्र सचल चलचित्र माध्यमेनापि सर्वत्र उपस्थितिः अस्ति। इयम् उपस्थितिः मूलरूपेण यदि मम भाषणम् अत्र न भवति तर्हि न सम्भवति। तात्पर्यं किमस्ति? मूलरूपेण साहचर्य नियमम् इति विषयं पुरस्कृत्य मम यद् भाषणं भवति, अत्र गृहे कक्षे स्थित्वा तद् भाषणं यत् सजीवं प्रसारणं भवति संस्कृत शौर्य पटल मुखेन, तत्र भाषणे कारणम् अस्ति। सजीव सचित्र प्रस्तुतौ भाषणस्य जनकम् अस्ति। अथ च अनेन भाषणेन वाराणस्यां, देहल्यां, सम्पूर्णेऽपि देशे, सम्पूर्णेऽपि संसारे मदीया उपस्थितिः विद्यते सचित्रा। साहचर्यमस्ति। यस्मिन् काले, यस्मिन् देशे मम अत्र उपस्थितिः अस्ति, तस्मिन् काले सर्वत्र देशे मदीया सजीवा उपस्थितिः चित्रमुखेन विद्यते। तर्हि यत्र मम भाषणं तत्रैव इयं सजीवा सचित्रा प्रसारणस्थितिः। अत्रापि द्वयोः सहचरणम् अस्ति। परम् अस्य सहचरणस्य अवगमे सर्वे समर्थाः न भवन्ति। बहवः एतादृशाः अपि जनाः सन्ति येषां परिचयः एव नास्ति। तत्र एवं
आधुनिकमुखेन सम्भाषणार्थं फलतः यदि एतद् उदाहरणम् अहं प्रस्तौमि, नैयायिकाः प्रस्तुवन्ति, तर्हि सर्वेषां तावत् बोधः सुकरः न भवेत्। एतदर्थम् उदाहरणं तादृशम् अस्माभिः गृह्यते यस्य उदाहरणस्य सार्वकालिकता सार्वदेशकता च भवेत्। तादृशम् उदाहरणं धूमवह्न्योः सहजं विद्यते। इदानीं भवान् पश्यतु, वह्निना सह एकस्मिन् अधिकरणे अवस्थानस्य नियमः अस्ति धूमे, अथवा धूमेन सह अवस्थानस्य नियमः अस्ति वह्नौ। इदानीं नियमस्य चर्चा अस्ति। सहचरणं तु धूमेन सह वह्नेः अपि अस्ति, वह्निना सह धूमस्य अपि अस्ति। परं सहचरणस्य नियमः कुत्र अस्ति एतत् ज्ञातव्यम्। सहचरणं द्विविधमस्ति। वह्निसहचरणं धूमे, धूमसहचरणं वह्नौ। सह वर्तमानत्वं, तर्हि धूमेन सह वर्तमानता वह्नौ अपि अस्ति, महानस चत्वर गोष्ठादौ। अथ च वह्निना सह वर्तमानता धूमेऽपि अस्ति, धूमेन सह वर्तमानता वह्नौ अपि अस्ति, तर्हि सह वर्तमानता तुल्या अस्ति। परं सह वर्तमानतायाः नियमः कुत्र अस्ति? धूम सह वर्तमानतायाः नियमः वह्नौ अस्ति, अथवा वह्नि सह वर्तमानतायाः नियमः धूमे अस्ति। अनुभवाधारेण एतत् निर्धारयितुं शक्यते। महानसे चत्वरे गोष्ठे कदाचित् कुत्र नियमः अस्ति इति निर्धारयितुं न शक्यते। परम् अयं दीपः, यः आरम्भे अपि अस्माभिः उदाहरणमुखेन प्रस्तुतः, तत्र दीपे स्थिते वह्निः अस्ति इति उच्यते, परं वह्निना सह वर्तमानः धूमः नास्ति यत्र। किम् आयातम् एतावता? वह्निना सह वर्तमानता याः अर्थात वह्नौ धूमेन सह वर्तमानतायाः नियमः नास्ति। अर्थात वह्निः यदा कदापि तिष्ठति तदा वह्निना सह तिष्ठति इति न। वह्निः सर्वदा धूमेन सह एव तिष्ठति इति नियमः नास्ति। तर्हि परं वह्निः कदाचित् एवमपि सुलभः भवति यदा धूमः तत्र सहचरः न भवति। तर्हि वह्नौ नियमेन धूमसाहचर्यं न भवति। दीपे एवमेव गैस् चुल्लिकायाम् एवमेव नैयायिकाः वदन्ति तप्तायः गोलके वह्निः अस्ति दीपवदेव, परं तत्र वह्नौ धूमसाहचर्यं नास्ति। तर्हि धूमेन सह विद्यमानतायाः नियमः वह्नौ नास्ति, धूमसाहचर्य नियमः
वह्नौ नास्ति। परं धूमः यः भवति सः सर्वदा वह्निना सह एव भवति, वह्निसहचरः एव भवति। वह्निसाहचर्यं तत्र नियमितं धूमे तिष्ठति। कुत्रापि इह संसारे धूमः तादृशः न दृष्टः यत्र धूमे वह्निसाहचर्यं न भवेत्। यस्मिन् अधिकरणे धूमः अस्ति तस्मिन् अधिकरणे वह्निः न स्यात्। अतः एवं विश्लेषणेन एतत् स्पष्टं भवति यत् वह्निः यदा भवति तदा नियमेन तत्र धूमः न भवति। अर्थात धूमसाहचर्यं वह्नौ नियतं नास्ति, नियमितं नास्ति। कदाचित् वह्नौ धूमसाहचर्यं भवति, कदाचित् वह्निः स्वसहचरं धूमं परित्यज्य स्वतन्त्रमपि तिष्ठति। परं द्वितीयः यः अस्ति सहचरः मित्रं वह्नेः, वायु सखायाः, वायु सखा अपि वह्निः भवति इति अस्माभिः कुत्रचित् दृष्टम्। अथ च वैज्ञानिकाः अपि वदन्ति यदि वायुः नास्ति चेत् वह्निः ऑक्सीजन विना तावत् समाप्तः भवति, नष्टः भवति, न ज्वलति। तर्हि वायोः यः सखा अस्ति वह्निः, सः वह्निः तर्हि सः वायुसखा अर्थात वायोः यः सहचरः अस्ति वह्निः, सः वह्निः स्वसहचरं धूमं श्रेयांसि बहुविघ्नानि इति भवति। अथ च एवं बाधाः यदि उपस्थिताः भवन्ति तर्हि एतद् अस्माभिः चिन्तनीयं यत् नूनम् अस्माभिः किञ्चित् श्रेष्ठं कर्म क्रियते। तर्हि वायोः सखा अस्ति वह्निः। अयं वह्निः धूम रूपं सहचरं परित्यज्यापि तिष्ठति। अतः धूम साहचर्यस्य धूमेन सह वर्तमानतायाः नियमः नास्ति वह्नौ। वह्निः सहचरं धूमं परित्यज्यापि तिष्ठति। मन्ये एतद् अवगतम्। इदानीं धूमं पश्यतु। धूमः तादृशः सहचरः अस्ति यः वह्निं स्वसहचरं परित्यज्य कदापि न तिष्ठति। यदापि तिष्ठति तदा सः स्वमित्रेण वह्निना सहैव तिष्ठति। तर्हि साहचर्यं द्विविधम्। एकं साहचर्यम् अस्ति वह्निसाहचर्यम्। वह्निसाहचर्यम् अस्ति धूमे। धूमे विद्यमानं यत् वह्निसाहचर्यम् अस्ति तत् नियतम् अस्ति, नियमयुक्तम् अस्ति। अर्थात धूमे वह्निसाहचर्यं सर्वदा तिष्ठति।
धूमे कदापि वह्नि साहचर्यस्य अभावः न भवति। सर्वदा धूमे वह्नि अधिकरण वृत्तिता भवत्येव। वह्नि अधिकरण वृत्तिता नाम वह्नि सामानाधिकरण्यम, एकाधिकरण्यम, सामानाधिकरण्यम। तर्हि धूमे वह्नि सह वर्तमानता अथवा वह्नि अधिकरण वृत्तिता अथवा वह्नि सामानाधिकरण्यम, अर्थात वह्नेः धूमस्य समानम अधिकरणम, समानम एकम अधिकरणम ययोः तौ समानाधिकरणम्। तर्हि वह्नि सामानाधिकरण्यम विद्यते धूमे नियतम। नियम विशिष्टम। अतः एतत् साहचर्यम् एव व्याप्तिः। यतः नियम विशिष्टं साहचर्यम् अस्ति, नियतं साहचर्यम् अस्ति। एतदेव उच्यते वह्नि सामानाधिकरण्यं व्याप्तिः। सिद्धान्तभूता या व्याप्तिः अस्ति सा व्याप्तिः इयमेव अस्ति, वह्नि सामानाधिकरण्यम्। तर्हि वह्नि सामानाधिकरण्यम् अर्थात वह्नि अधिकरण वृत्तित्वं धूमे नियमितम् अस्ति। अर्थात धूमः नियमेन वह्न्यधिकरण वृत्तिः भवति, वह्नि सहचरः भवति, वह्नि साहचर्यं तत्र तिष्ठति। तर्हि साहचर्यं वह्न्यधिकरण वृत्तित्वं वह्नि सामानाधिकरण्यम् एतत् सर्वं पर्यायभूतमस्ति। अत्र मनागपि कश्चन भेदः नास्ति। तर्हि एतावता अस्माभिः एतत् अवगतं यत् वह्नौ धूमसहवर्तमानत्वम् अथवा धूमाधिकरणवृत्तित्वम् अथवा धूमसामानाधिकरण्यं नियतं नास्ति। महानसे अस्ति धूमसामानाधिकरण्यं वह्नौ, चत्वरे अस्ति धूमसामानाधिकरण्यं वह्नौ, गोष्ठे अस्ति धूमसामानाधिकरण्यं वह्नौ, यज्ञशालायाम् अस्ति धूमसामानाधिकरण्यं वह्नौ, परम् अत्र प्रज्वालिते दीपे वह्नौ धूमसामानाधिकरण्यं नास्ति। अयो गोलके तप्ते धूमसामानाधिकरण्यं नास्ति, धूमसाहचर्यं नास्ति, धूमसहवर्तमानत्वं नास्ति। गैसचुल्लिकायां धूमसहवर्तमानत्वं नास्ति वह्नौ। तर्हि वह्नौ धूमसहवर्तमानत्वम् अथवा धूमसहचरितत्वं अथवा धूमसाहचर्यं नियमितं नास्ति, नियतं नास्ति। अतः तत्साहचर्यं वह्नौ विद्यमानं न व्याप्तिः। अतः उच्यते नियतसाहचर्यं व्याप्तिः। नियतं नाम नियमविशिष्टं। नियमविशिष्टं नाम यत्र यत्र वह्निः तत्र तत्र धूमाधिकरणवृत्तित्वम् एतद् भवेत् नियमेन। परम अत्र वह्निः अस्ति, वह्निः नाम वह्नित्वं। यत्र यत्र वह्नित्वम् अत्र वह्नित्वम् अस्ति दीपे, परम अत्र वह्न्यधिकरणवृत्तित्वं नास्ति। तर्हि एतत् साहचर्यं नियतं नास्ति। अतएव साहचर्य नियमः व्याप्तिः, अथ च नियत साहचर्यं व्याप्तिः एतदपि उच्यते। साहचर्य नियमः व्याप्तिः, अथ च अस्य साहचर्य नियमस्य यदि अवधारणं क्रियते चेत् नियत साहचर्यमपि अवगतं भवति। तर्हि नियत साहचर्यं व्याप्तिः एतदपि उच्यते। तर्हि एतत् सहवर्तमानत्वं वह्नौ यदस्ति धूमसहवर्तमानत्वं तत् नियमितं नास्ति। अयं वह्निः धूमेन सह नियमितं न वर्तमानः भवति।
परम धूमः अपि वह्निसहचरितः अस्ति। वह्निसाहचर्यं धूमेऽपि अस्ति, परं धूमे विद्यमानं यद् वह्निसाहचर्यम् अस्ति तत् नियमितम् अस्ति। कदापि धूमः स्वसहचरं स्वाधिकरणे विद्यमानं वह्निं परित्यज्य न तिष्ठति। यत्र कुत्रापि धूमः अवस्थितः भवति तत्र नियमितं वह्निः भवत्येव। अब पश्यतु भवान्, एकः एतादृशः विद्यते सहचरः, यः स्वसहचरं परित्यज्य कदापि न तिष्ठति। तर्हि तादृशं सहचरम् अवलोक्य आपामरः अपि सामान्यः अपि जनः एतत् अनुमातुं प्रभवति यत् यस्य अयं सहचरः अस्ति सः अपि अत्र विद्यते। तर्हि धूमः नियमेन वह्निसहचरः अस्ति, अतएव धूमम् अवलोक्य अवच्छिन्नमूलां धूमरेखां पर्वते अवलोक्य अदृश्यस्यापि अप्रत्यक्षस्यापि धूमस्य पर्वते नितम्बस्थितस्य अनुमानं कर्तुं शक्यते। कथं? यतः इयं दृढा व्याप्तिः अस्ति, अयं दृढः निश्चयः अस्ति अस्माकं यद् धूमः कदापि स्वसहचरं परित्यज्य एकाकी न तिष्ठति। धूमे व्याप्तिः अस्ति, धूमे वह्निसाहचर्य नियमः अस्ति। धूमः नियमेन वह्निना सहैव तिष्ठति। अयं दृढः निश्चयः अस्ति व्यवहाराधारेण। तर्हि साहचर्य नियमः व्याप्तिः। अयं साहचर्य नियमः यत्र अस्ति तत्रैव व्याप्तिः अस्ति। व्याप्तेः इदमेव लक्षणम् अस्ति, साहचर्य नियमः। तर्हि धूमे यस्य साहचर्य नियमः अस्ति यत्र तत्र तस्य व्याप्तिः अस्ति। धूमे वह्नि न सह वर्तमानत्वस्य नियमः अस्ति, अतः धूमे वह्नेः व्याप्तिः विद्यते। वह्नौ धूमसाहचर्यस्य नियमः नास्ति, धूमेन सह वर्तमानतायाः नियमः नास्ति, अतः वह्नौ साहचर्य नियमस्य विद्यमानत्वात् व्याप्ति लक्षणं नास्ति। वह्नौ व्याप्तिः नास्ति, वह्निः धूमस्य व्याप्यः नास्ति इति निश्चितं भवति। तर्हि एतावता अस्माभिः एतद् विज्ञातं यत् यत्र यत्र धूमः तत्र तत्र वह्निः इति अभिनयः अस्ति। बहुषु स्थलेषु एतदुक्तं यत्र यत्र वीप्सा अस्ति तया वीप्सया तत्र धूमे व्याप्यता अवगम्यते। तत्र तत्र इति कथनेन तत्र व्यापकता जायते। एतत् सर्वं तत्र तत्र प्रोक्तमस्ति। परं यत्र धूमः तत्र वह्निः वदतु। अथवा यत्र यत्र धूमः तत्र तत्र वह्निः इति वदतु। अथवा यत्र धूमः तत्राग्निः इति वदतु। अभिनयः कथमपि कर्तुं शक्यते, परं तस्य तात्पर्यम् एतदेव अस्ति यत् द्वयोः सहवर्तमानता भवति। वह्नौ अपि धूमेन सह वर्तमानता अस्ति, धूमेपि वह्निना सह वर्तमानता अस्ति, परम अनयोः वर्तमानतयोः कुत्र नैयत्यम् अस्ति, कुत्र सह वर्तमानतायां, कुत्र सामानाधिकरण्ये नियतता अस्ति,
नियमः विद्यते इति अवधारणीयम्। और यत्र साहचर्यं नियमितं तिष्ठति, यत्र साहचर्यं नियमितं भवति तदेव साहचर्यं व्याप्ति इति निर्धार्यते अस्माभिः। साम्प्रतम् एकः प्रश्नः आगच्छति। सः प्रश्नः तावत् भवद्भिः ज्ञातव्यः। साहचर्य नियमः व्याप्तिः, नियत साहचर्यं व्याप्तिः, वह्नि साहचर्यं धूमे नियतम् अस्ति, नियम विशिष्टम् अस्ति। अर्थात व्यापकम् अस्ति। नियतं नाम व्यापकं साहचर्यं व्याप्तिः। व्यापकं साहचर्यम् इत्यस्य अतः उच्यते व्यापक सामानाधिकरण्यम्। तर्हि तत्र किमस्ति? हेतोः व्यापकं धूमस्य व्यापकं वह्निः, तस्य वह्नेः सामानाधिकरण्यम् अस्ति धूमे। एतत् सामानाधिकरण्यं सिद्धांत लक्षणभूतम् अस्ति व्याप्तेः इति प्रोक्तम्। अत्र किम् उच्यते? नियतं साहचर्यम् अस्ति, साहचर्ये नियमः अस्ति। साहचर्यं व्यापकम् अस्ति। पश्यतु, वह्नि अधिकरण वृत्तित्वं वह्नि साहचर्यम् अस्ति। एतत् भवद्भिः ज्ञातमेव यत् वह्न्यधिकरण वृत्तित्वं वह्नि सामानाधिकरण्यं धूमे अस्ति। एतद् धूमे विद्यमानं वह्न्यधिकरण वृत्तित्वं यत् अस्ति तत् नियम विशिष्टम् अस्ति, तत् नियतम् अस्ति। इत्यस्य किं तात्पर्यम्? तन्निष्ठ अत्यन्ताभावा प्रतियोगी अस्ति। नियतं नाम व्यापकं सामानाधिकरण्यम्। तत्पदेन गृह्यते धूमः। धूमे वह्नि सामानाधिकरण्यस्य अभावः नास्ति। धूमः यः अस्ति सः वह्न्यधिकरण वृत्तिः एव अस्ति सर्वदा नियमेन। तर्हि कदापि एतद् न वक्तुं शक्यते यत् धूमे तद्वृत्ति अर्थात धूमवृत्ति अत्यंताभावः अर्थात धूमाधिकरण वृत्तित्वाभावः अस्ति। धूमाधिकरण वृत्तित्वमेव अस्ति। तो तद्वृत्ति अत्यंताभाव धूमाधिकरण वृत्तित्वस्य अभावः नास्ति। धूम सहचरितत्वस्य अभावः नास्ति। धूम साहचर्यस्य अभावः नास्ति। धूम साहचर्यं सर्वदा वह्नि साहचर्यं सर्वदा धूमे तिष्ठति। वह्नि साहचर्यं सर्वदा धूमे तिष्ठति। वह्नौ धूम साहचर्यं सर्वदा न तिष्ठति। अत्र दीपे नास्ति, अतएव दीपः अत्र स्थापितः। अन्यथा स्थाप्यते भगवतः गणेशस्य आराधनार्थं, निर्विघ्नता साधनार्थं, निर्विघ्नतया विषयावगमार्थं। तर्हि अत्र दीपे धूमाधिकरण वृत्तित्वं नास्ति। अतः अत्र दीपनिष्ठ धूमाधिकरण वृत्तित्वा भावः अस्ति। तन्निष्ठ अत्यंताभाव प्रतियोगित्वमेव अस्ति। धूमाधिकरण वृत्तित्वे अत्र धूमाधिकरण वृत्तित्वं नास्ति। तर्हि दीपनिष्ठ अभावः धूमाधिकरण वृत्तित्वाभावः।
तस्य प्रतियोगित्वमेव धूमाधिकरणवृत्तित्वे। तर्हि एतद् धूमाधिकरणवृत्तित्वं यदस्ति तद् व्यापकं नास्ति। एतत् सामानाधिकरण्यं धूमाधिकरणवृत्तित्वरूपं व्यापकं नास्ति, वह्निव्यापकं नास्ति, अर्थात वह्नित्वव्यापकं नास्ति। अर्थात वह्नित्ववती दीपके अत्यन्ताभावस्य यः प्रतियोगी भविष्यति सः व्यापकः न भविष्यति। अत्यन्ताभावस्य अर्थात धूमाधिकरण वृत्तित्वाभावस्य धूमसाहचर्यस्य अभावः एव अस्ति, तस्य प्रतियोगित्वमेव अस्ति, अतः अव्यापकत्वम् अस्ति। एतद् व्यापकं सामानाधिकरण्यं नास्ति, एतद् व्यापकं साहचर्यं नास्ति। अतः व्यापकं साहचर्यं व्याप्तिः, अतः व्यापक साहचर्य रूपा व्याप्तिः अत्र वह्नौ नास्ति, परं धूमे अस्ति। कथं? धूमः यः अस्ति तत्र वह्नि साहचर्यम् अस्ति, सः सर्वदा वह्निना सह एव तिष्ठति। कदापि धूमः उत्तराखण्डे बद्रीनाथ क्षेत्रे उच्चे पर्वत नितंबे वह्निः न दृश्यते, परं धूमः दृश्यते। असः धूमः अपि वह्नि सहचरितः भवति। अनुमानं विधाय यदा तत्र गम्यते नितंबे तर्हि तत्र वह्निः अवलोक्यते। तर्हि कदापि धूमः वह्निं परित्यज्य न तिष्ठति। अर्थात वह्न्यधिकरण वृत्तित्वं वह्नि साहचर्यं वह्नि सह वर्तमानत्वं धूमे विद्यते। अतः धूमनिष्ठ वह्नि साहचर्या भावः न मिलिष्यति। तो वह्निनिष्ठ अत्यंताभाव अप्रतियोगित्वम् अस्ति। तर्हि तद्वन्निष्ठ अत्यंताभाव तन्निष्ठ अत्यंताभाव अप्रतियोगित्वमेव व्यापकत्वम्। एतादृशं धूमत्ववत् धूमनिष्ठ अत्यंताभाव अर्थात वह्न्यधिकरण वृत्तित्वा भावः नास्ति। अतः तस्य अन्यः कश्चन घटाभावादिः मिलिष्यति, तस्य अभावस्य अप्रतियोगित्वं वह्न्यधिकरण वृत्तित्वे अस्ति। अतः एतत् वह्निसाहचर्यं यदस्ति एतत् धूमव्यापक वह्नि सामानाधिकरण्यं यदस्ति तत् नियतम् अस्ति, नियमविशिष्टम् अस्ति। अतः एवं वक्तुं शक्यते नियत साहचर्यं व्याप्ति। अथ च अयं यः नियमः अस्ति, इयं या व्याप्तिः अस्ति, सा व्याप्तिः धूमे अस्ति। अतः धूमः नियत साहचर्य युक्तः व्याप्यः इति उच्यते। इदानीं सामान्यतया किं भवति, तद्वन्निष्ठ अत्यन्ताभाव अप्रतियोगित्वं व्यापकत्वम् इति उच्यते। धूमस्य व्यापकः वह्निः भवति, तर्हि धूमवत् महानसे विद्यमानः अत्यन्ताभावः वह्न्यभावः न मिलते। यतः धूमः सर्वदा वह्निना सह तिष्ठति, तदुत्तमेव। तस्य अर्थात धूमवति विद्यमानः अत्यन्ताभावः वह्नेः अभावः न मिलिष्यति, अन्यः कश्चन अभावः, तस्य अभावस्य अप्रतियोगित्वं वह्नौ। तर्हि तद्वन्निष्ठ अत्यन्ताभाव अप्रतियोगित्वं व्यापकत्वं भवति, नैयत्यं भवति, नियतत्वं भवति। अत्र तन्निष्ठ अत्यन्ताभाव अप्रतियोगित्वं व्यापकत्वम् इति कथम् इति प्रश्नः कदाचित् भवितुम् अर्हति। परं तन्निष्ठ अत्यन्ताभाव अप्रतियोगित्वमपि व्यापकत्वं भवति इति ज्ञातव्यं। कथं? जगद्व्यापकः विष्णुः इति व्यवहारः अस्ति। विष्णुः जगद्व्यापकः, अर्थात संसारे विष्णुः सर्वत्र अभिव्याप्य तिष्ठति। अस्य को अर्थः भविष्यति? जगत् अर्थात संसारः। तन्निष्ठः अत्यन्ताभावः कदापि विष्णोः अभावः न मिलिष्यति। अतः अत्यन्ताभाव अप्रतियोगित्वं विष्णुः अस्ति। तर्हि जगद्व्यापकः विष्णुः योऽयं व्यवहारः भवति, अत्र व्यवहारे एतादृशः एव नियमः अस्ति। अर्थात जगति जगद्व्यापकः यस्य व्यापकः तन्निष्ठ जगद्निष्ठ
अत्यन्ताभावः विष्णोः अभावः नास्ति, कश्चन अन्यः अभावः भविष्यति, तस्य अभावस्य अप्रतियोगित्वं विष्णौ अस्ति, अतः जगद्व्यापकत्वं सिद्धं भवति। तथैव धूमस्य व्यापकम् अस्ति वह्नि साहचर्यम्, अर्थात वह्न्यधिकरण वृत्तित्वं, वह्नि सामानाधिकरण्यं। कथमस्ति? धूमनिष्ठ अत्यन्ताभावः वह्न्यधिकरण वृत्तित्वस्य अभावः न मिलिष्यति, अतः धूमवृत्ति अत्यन्ताभावः कश्चन अन्यः अयं न मिलिष्यति। अत्यन्ताभाव अप्रतियोगित्वं तत्र वह्न्यधिकरण वृत्तित्वे आगतम्, अतः अप्रतियोगी व्यापकं नियतम् एतत् सामानाधिकरण्यं जातं, वह्नि सामानाधिकरण्यम्, अतः एतत् वह्नि सामानाधिकरण्यं व्याप्तिः। तर्हि मन्ये एकहोरात्मकः कालः मम साम्प्रतम् अवसितः प्रायः इति न अवसितः, प्रायः 12 अस्माभिः स्वीयं व्याख्यानम् आरब्धं, साम्प्रतम् एतत् परिपूर्णं भवति। सिद्धान्तव्याप्तेः पूर्वपक्षभूतायाः व्याप्तेः मूलं तर्कसंग्रहादिषु निरूपते साहचर्यनियमो व्याप्तिः इत्येवं विधे व्याप्तिलक्षणी एव अस्ति इति संक्षिप्य अस्माभिः अद्य प्रतिपादितम्। अस्य प्रतिपादनेनानेन एतत् सिद्धं यत् नियतसाहचर्यं व्याप्तिः, साहचर्यनियमः वा व्याप्तिः इति सिद्धं भवति। साहचर्यं द्विविधं, धूमे अपि वह्नि साहचर्यं महानस चत्वरगोष्ठादौ दृष्टं, वह्नौ अपि धूमसाहचर्यं दृष्टं, परं वह्नौ दीपादौ विद्यमानं धूमसाहचर्यं नास्ति, अर्थात वह्नौ धूमसाहचर्यं नियतं नास्ति। कदाचित् महानस चत्वरगोष्ठादौ भवति, परं दीपे अयो गोलकादौ न भवति। परं धूमे सर्वदा वह्निसाहचर्यं नियतं भवति, नियमेन भवति। अतएव व्यापक सामानाधिकरण्यं व्याप्तिः, नियत साहचर्यं व्याप्तिः, साहचर्य नियमः व्याप्तिः इति सिद्धं भवति। अथ च परंपरया अस्माभिः एतत् अवगतं यत् तर्कसंग्रहादिषु सामान्यतया सरलतया पदद्वयात्मकेन वाक्येन साहचर्यनियमः इत्यादृशेन यत्किमपि निरूपितं भवति तत्सर्वं सारतत्त्वं सिद्धान्ततत्त्वं भवति। अतएव बालानां सिद्धान्ततत्त्वपरिचयः अस्माकं पूर्वजैः मनीषिभिः कार्यते। अयं शास्त्रचर्चायाः क्रमः संस्कृतशौर्यं सदृशैः तावत् स्थानविशेषैः प्रसारितः भवेत् इति गणेशचरणयोः सम्प्रार्थ्य अहं स्वीयं वक्तव्यम् अत्रैव पूरयामि। नमस्काराः, धन्यवादाः।